ನಮಸ್ಕಾರ ವೆಲ್ಕಮ್ ಬ್ಯಾಕ್ ಟು ಮೈ ಚಾನೆಲ್ ಈ ವಿಡಿಯೋದಲ್ಲಿ ರೋಹಿಣಿ ನಕ್ಷತ್ರದವರು ವಿಷ್ಣು ಸಹಸ್ರನಾಮದ ಯಾವ ಶ್ಲೋಕಗಳನ್ನು ಹೇಳಿಕೊಳ್ಳಬೇಕೆಂದು ತಿಳಿಸುತ್ತೇನೆ ಒಂದನೇ ಪಾದದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ ರುದ್ರೋ ಬಹುಶಿರಾ ಬಬೃಹು ವಿಶ್ವ ಶುಚಿ ಶ್ರವಾಹ ಅಮೃತ ಶಾಶ್ವತ ಸ್ಥಾನುಹು ವರೋಹೋ ಮಹಾತಪ रुद्रो बहुशिरा बभ्रुः विश्वयोनिशुचिश्रवाः अमृतशाश्वतस्ताणुः वरारोहो महातपाः रुद्रो बहुशिरा बहुशिराबभ्रुः विश्वयोनिशुचिश्रवाः अमृतशाश्वतस्ताणुः वरारोहो महातपाः रुद्रो बहुशिरा बहुशिराबभ्रुः विश्वयोनिशुचिश्रवाः अमृतशाश्वतस्ताणुः वरारोहो महातपाः रुद्रो बहुशिराबभ्रुः विश्वयोनि शुचिश्रवाः अमृतशाश्वतस्ताणुः वरारोहो महातपाः रुद्रो बहुशिराबभ्रुः विश्वयोनिशुचिश्रवाः अमृतशाश्वतस्ताणुः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुः विश्वयोनि शुचिश्रवाः अमृतशाश्वतस्ताणुः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिशुचिश्रवाः अमृतशाश्वतस्ताणुः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिशुचिश्रवाः अमृतशाश्वतस्ताणुः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिशुचिश्रवाः अमृतशाश्वतस्ताणुः वरारोहो महातपाः ರುದ್ರೋ ಬಹುಶಿರ ಬುಶ್ವೋ ಶುಚಿಶ್ರವಾಹ ಅಮೃತ ಮಹಾತಪಾಹ ಎರಡನೇ ಪಾದದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ ಸರ್ವ ವಿಶ್ವಕ್ಸೇನೋ ಜನಾರ್ಧನ ವೇದೋ ವಿದವ್ಯಂಗೋ ವೇದಾಂಗೋ ವೇದವಿತ್ ಕವಿಗ ವಿಶ್ವಕ್ಸೇನೋ ಜನಾ

सर्वग सर्वविद्वानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः सर्वग सर्वविद्वानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः सर्वग सर्वविद्वानुः विश्वक्सेनो जनार्दनः

ಸರ್ವಗ ಸರ್ವ ವಿದ್ವಾನು ವಿಶ್ವಕ್ಸೇನೋ ಜನಾರ್ದನ ವೇದೋ ವೇದ ವಿದವ್ಯಂಗೋ ವೇದಾಂಗೋ ವೇದ ವಿತ್ ಸರ್ವಗ ಸರ್ವ ವಿದ್ವಾನು ವಿಶ್ವಕ್ಸೇನೋ ಜನಾರ್ದನ ವೇದೋ ವೇದ ವಿದವ್ಯಂಗೋ ವೇದಾಂಗೋ ವೇದ ವಿತ್ ಮೂರನೇ ಪಾದದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंश्रचतुर्भुजः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंश्रचतुर्भुजः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृता कृतः चतुरात्मा चतुर्व्यूह चतुर्दंश्रचतुर्भुजः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृता कृतः चतुरात्मा चतुर्व्यूह चतुर्दंश्रचतुर्भुजः लोकाध्यक्षः सुराध्यक्षो धर्माद्यक्षक्रिता क्रिता चतुरात्मा चतुरव्युहा चतुरदंशर लोकाध्यक्षः सुराध्यक्षो लोकाद्यक्षा सुराद्यक्षो चतुरात्मा चतुरव्युहा चतुरदंशर लोकाद्यक्षा सुराद्यक्षो धर्माद्यक्षक्रिता चतुरात्मा चतुरव्यु हा चतुरदंशर चतुरबुजा हा चतुरात्मा चतुरव्यु हा चतुरदंशर चतुरबुजा चतुरात्मा चतुर्व्यूहा चतुर्दंश्र चतुर्भुज लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृता चतुरात्मा चतुर्व्यूहा चतुर्दंश्र चतुर्भुज लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृता चतुरात्मा चतुर्व्यूहा चतुर्दंश्र चतुर्भुज ನಾಲ್ಕನೇ ಪಾದದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ ಭೋಕ್ತ ಸಹಿಷ್ಣುರ್ ವಿಶ್ವಯೋನಿ ಪುನರ್ವಸು ಅನಘೋವಿಸು ಭ್ರಾಜಿಷ್ಣುರ್ಭೋಜನಂ ಭೋಕ್ತ ಸಹಿಷ್ಣುರ್ಜಗದಾಧಿಜ ಅನಘೋವಿ ಜಯೋಜೇತ ವಿಶ್ವಯೋನಿ ಪುನರ್ವಸು

भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगोविजयोजेतानिपुनर्वसुः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगोविजयोजेता विश्वयोनिपुनर्वसुः ಈ ವಿಡಿಯೋದಲ್ಲಿ ರೋಹಿಣಿ ನಕ್ಷತ್ರದವರು ಯಾವ ಶ್ಲೋಕಗಳನ್ನು ಹೇಳಿಕೊಳ್ಳಬೇಕೆಂದು ತಿಳಿಸಿದ್ದೇನೆ ಈ ವಿಡಿಯೋ ನಿಮಗೆ ಇಷ್ಟವಾಗಿದ್ದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಕಮೆಂಟ್ ಹಾಗೂ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡುವುದನ್ನು ಮರೆಯಬೇಡಿ ಧನ್ಯವಾದಗಳು